सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। एकदा कश्चन मनुष्यः बहुभिः दुःखैः पीडितः सन् ईश्वरसमीपं गतवान्। दृष्टमात्रे एव ईश्वरे सः उच्चैः आक्रोशं कर्तुम् आरब्धवान्। भो ईश्वर, भवान् सदा कथयति यत् अहं जगतः सर्वेषां जीवानां रक्षणं करोमि, सर्वेषां दुःखानि दूरीकृत्य तेभ्यः सुखं प्रददामि। ये मां ध्यायन्ति, ये च मां न ध्यायन्ति, तेषां सर्वेषामपि योगक्षेमं वहामि इति। परन्तु मम तत्र विश्वासः एव अपगतः अस्ति, यतः अहं तु सदा भवतः प्रणिधानं पूजादिकं च करोमि, नित्यं भवन्तं ध्यायामि, सर्वेषु कार्यजातेषु भवन्तमेव महत्तमत्वेन प्रकल्पयामि, सर्वेषां कार्याणाम् उत्तरदायित्वं भवतः एव इति दृढतया मन्ये। तथापि अहं नितान्तं बहुभिः दुःखैः पीडितः भवामि। अतः मन्ये अहं यत् भवतः योगक्षेमवहनादिकानि सर्वाणि अपि वचनानि वृथा एव, उत्तरदायित्वधारणाभिमानः अपि मिथ्या एव। अतः मया विनिश्चितं यत् अद्य प्रभृति अहं भवतः सेवां न करिष्यामि, येषोऽहं गच्छामि इति। ईश्वरः तु एतत् श्रुत्वा मन्दं मन्दं स्मित्वा मधुरस्वरेण तं कथितवान्, भो बन्धो, धीरः भवतु, समाश्वासितु, एवम् अकुलो मा भवतु, उपविशतु अत्र इति। ततः सः चित्रगुप्तम् आहूय तम् आदिष्टवान्, चित्रगुप्त, भवतः पुस्तकात् अस्य मनुष्यस्य जीवनपथप्रदर्शकं चित्रम् आनयतु तावत् इति। एवम् इति उक्त्वा चित्रगुप्तः गत्वा तत् पुस्तकम् आनीतवान्। ईश्वरः तत् पुस्तकम् उद्घाट्य तत्र एकं चित्रं मनुष्याय दर्शयित्वा कथितवान्, यद्यपि मयि भवतः विश्वासः नास्ति, तथापि पश्यतु एतत्। अस्मिन् यत्र यत्र तव पदचिह्नानि सन्ति, तत्र तत्र अन्यानि अपि पदचिह्नानि दृश्यन्ते, तानि मम एव। अनेन एव निश्चीयते यत् अहं सदैव तव साहाय्यं करोमि, सहगामी भूय च दुःखेभ्यः भवतः रक्षणमपि करोमि, भवतः योगक्षेमम् अपि वहामि इति। मनुष्यः क्रोधाविष्टः एव आसीत्। सः ईश्वरहस्तात् तच्चित्रम् आकृष्य सम्यक् द्रष्टुम् आरब्धवान्। सहसा तस्य दृष्टिः चित्रस्य एकस्मिन् भागे पतिता। सः तु तस्य आपत्कालस्य विभागः आसीत्। तत्र च पदचिह्नानाम् एका एव परिपाटी आसीत्। एतद् दृष्ट्वा सः चित्रं स्वीकृत्य ईश्वरोऽपि प्रक्षिपन् उक्तवान्, पश्यतु पश्यतु अत्र, यत्र मम आपत्तिकालः अस्ति, तत्र एव भवान् मां विहाय अन्यत्र गतवान् दृश्यते। अतः एव अत्र पदचिह्नानाम् एका एव पङ्क्तिः लक्ष्यते। अतः भवान् असत्यमेव वदति इति। ईश्वरः उच्चैः हसित्वा कथितवान्, भो, किं भवता चिन्तितं यत् अत्र किमर्थम् एका एव पदचिह्नपङ्क्तिः अस्ति इति? मनुष्यः तारस्वरेण अवदत्, किम् अत्र चिन्तनीयं? स्पष्टमेव एतत् यत् भवान् आपत्तिकाले एव मां विस्मृतवान् इति। ईश्वरः मञ्जुलस्वरेण तं सान्त्वयन् इव कथितवान्, भोः, नैवम्, इदं भवतः चिन्तनम् अयोग्यम्। अत्र एका एव पदचिह्नपङ्क्तिः दृश्यते यत् तस्य कारणं तु इदं, यदा भवान् बहुभिः दुःखैः पीडितः सन् दुरवस्थाम् अनुभूतवान्, तदा अपि अहं भवतः पार्श्वे एव आसम्, किन्तु
भवान् हि दुःखपीडितः सन् चलितुमपि समर्थः न आसीत्। अतः अहं भवन्तं मम स्कन्धयोः आरोप्य चलितवान्। अनेन एव कारणेन अस्मिन् चित्रे आपत्तिकालभागे एका एव पदचिह्नपङ्क्तिः दृश्यते। अवबुद्धम् अधुना इति। एतत् श्रुत्वा भृशं लज्जितः मनुष्यः पुनः पुनः ईश्वरात् क्षमां प्रार्थितवान्। वृथा दोषारोपणार्थम् आत्मानं निन्दन् स्वस्थानं प्रत्यागतः।